कुर्मः। अनन्तरम् अद्यतनकक्षां प्रारम्भं कुर्मः। पठामि संस्कृतं। सर्वे म्यूट् मध्ये अनुगायन्तु। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। म्यूट् मध्ये कृपया। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अस्तु, सर्वेभ्यः नमस्कारः। नमस्कारः महोदय। नमस्कारः। सर्वे सम्यक् रूपेण दर्शयन्ति वा? अस्तु, नमस्कारः। सर्वे कृपया वीडियो उद्घाटयतु। प्रतिदिनं प्रतिवर्गे अहं वदामि वीडियो उद्घाटयतु सर्वे। अस्तु, रामः रामः कृष्णः। सर्वे म्यूट् मध्ये उच्चैः वदन्तु। म्यूट् मध्ये सर्वे उच्चैः वदन्तु। अस्तु, रामः कृष्णः रामः कृष्णः गणेशः आञ्जनेयः आञ्जनेयः गिरीशः सतीशः। एवमेव चषकः चषकः चमसः चमसः कंसः कंसः। अस्तु, रामः कृष्णः गणेशः आञ्जनेयः चषकः चमसः कंसः दर्पणः स्यूतः। अह अह अह। सर्वे सर्वे सम्यक् रूपेण सावधानेन शृण्वन्तु। रामः चषकः, कृष्णः चमसः, आञ्जनेयः स्यूतः, दर्पणः शिवः। सर्वे पुल्लिङ्गशब्दाः। अस्तु, सीता आकारं सीता, माला, गीता, ललिता, शारदा। अस्तु, स्थालिका, पेटिका पेटिका, छुरिका पेटिका छुरिका, साटिका पेटिका छुरिका, स्थालिका शाटिका। अवगतम्? सीता, गीता, राधा, यशोदा, स्थालिका, पेटिका, छुरिका, माला। आ आ आ। सर्वे स्त्रीलिंग शब्दाः। अस्तु, अनन्तरं नपुंसकलिंग शब्दाः। मित्रं मित्रं नपुंसकलिंग शब्दाः। मित्रं, पर्णं पर्णं, पत्रं, पुस्तकं, नगरं, भवनं, गृहं। पुनः सर्वे उच्चैः वदन्तु। मित्रं, पर्णं, पत्रं, पुस्तकं, नगरं, कंकणं, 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 कंकतं, कंकतं, गृहं, कन्दुकम्। एवं सर्वे नपुंसकलिंग शब्दाः। अम् अम् अम्। अह
अह अह पुल्लिङ्गशब्दाः आ आ स्त्रीलिङ्गशब्दाः अम् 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 नपुंसकलिङ्गशब्दाः भवानी जननी नारी पार्वती सरस्वती ई नारी जननी भवानी पार्वती सरस्वती भगिनी कूपी दर्वी लेखनी अंकनी कर्तरी अवगतं पुनः एकवारं भवानी ई भवानी सरस्वती देवी देवी पार्वती गौरी द्रौपदी अस्तु पुनः लेखनी अंकनी कर्तरी कूपी दर्वी ईकारान्त श्रीलिंग शब्दाः ईकारान्त श्रीलिंग शब्दाः बालकः बालिका बालकः बालिका ईकारान्त बालकः पुल्लिंग शब्दः बालिका युवकः युवती युवकः युवती पुरुषः पुरुषः महिला पुरुषः महिला वृद्धः वृद्धः वृद्धा वृद्धि नास्ति वृद्धि अर्थं सम्यक् न भवति भिन्नं भवति अस्तु वृद्धा आकारान्त श्रीलिंग शब्दाः पुनः बालकः बालिका युवकः युवती पुरुषः महिला वृद्धः वृद्धा जनकः जनकी नास्ति जननी जनकः जननी सहोदरः सहोदरी सहोदरी ज्येष्ठः कनिष्ठः ज्येष्ठः ज्येष्ठा कनिष्ठः कनिष्ठा पुनः सहोदरः जनकः जननी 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 सम्यक् प्रथमं सर्वे म्यूट् मध्ये स्थित्वा वदन्तु अनन्तरम् अहं पृच्छामि अहं नाम आह्वयामि तदनन्तरं वदतु अस्तु प्रथमं सर्वे शृण्वन्तु सावधानेन अवगच्छन्तु प्रथमं जनकः जननी सहोदरः सहोदरी ज्येष्ठः ज्येष्ठा कनिष्ठः कनिष्ठा पुत्रः पुत्री पुत्री पुत्रः पुत्री मातामहः मातामही पितामहः पितामही दौहित्रः दौहित्री पौत्रः पौत्री पुनः एकवारम् अहं वदामि अहं नाम वदामि एकम् एकं वदन्तु अस्तु सर्वे वीडियो उद्घाटयतु अन्यथा अहं न पृच्छामि अर्चना भगिनी जनकः विजयलक्ष्मी भगिनी कृपया म्यूट् मध्ये स्थितु विजयलक्ष्मी भगिनी अस्तु धन्यवादः जनकः जननी उत्तमं सहोदरः सहोदरी ज्येष्ठः ज्येष्ठा उत्तम उच्चैः वदन्तु चाय पिबति वा चायं पिबति वा अस्तु उच्चैः वदन्तु अस्तु कनिष्ठः कनिष्ठा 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 विजयलक्ष्मी भगिनी बहु उत्साहः अस्ति अस्तु पुत्रः पुत्री पुत्री मातामहः
मातामही पितामहः पितामही मातामहिः नास्ति पितामही माता एकनिमिषं विजयलक्ष्मी भगिनी कृपया म्यूट् मध्ये भवन्तु अस्तु धन्यवादः अर्चना भगिनी वदतु सर्वे अहं पृच्छामि पुनः चिन्ता मास्तु सर्वे अवकाशं ददामि अस्तु मातामहः मातामही उत्तमं पितामहः पितामही पौत्रः पौत्री पौत्री दौहित्रः दौहित्री दौहित्री उत्तमम् उत्तमं कस्तूरी भगिनी महोदय दौहित्री दौहित्री अहम् अनन्तरं वदामि अर्धं सर्वे अहम् अनन्तरं वदामि प्रथमं पदं शृण्वन्तु पदं जानन्तु अस्तु जनकः जनकः जननी अनुराधा भगिनी कृपया म्यूट् मध्ये भवन्तु अस्तु धन्यवादः सहोदरः सहोदरी उत्तमं ज्येष्ठः ज्येष्ठा कनिष्ठः कनिष्ठा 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 महोदय कनिष्ठा महाप्राणमस्ति कनिष्ठा कनिष्ठा नास्ति कनिष्ठा आकारान्तम् अस्तु पितामहः पितामही मातामहः मातामही पुत्रः पुत्री पौत्रः पौत्री दौहित्रः दौहित्री दौहित्री पौत्री दौहित्री इत्युक्ते पौत्री सन्स् सन् पौत्रः डाटर्स् सन् पौत्री अस्तु सन्स् डाटर् नास्ति नास्ति एकनिमिषं पौत्रः पौत्री सन्स् डाटर् सन्स् सन् अस्तु अवगतं डाटर्स् डाटर् डाटर्स् सन् दौहित्रः दौहित्री अवगतं मनमडु मनमरालु अस्तु सर्वे अवगतं वा बान्धवाः अस्तु सर्वे अस्तु अन्नपूर्णा भगिनी नर्तकः नर्तकः नर्तकी नर्तकी नर्तकः नर्तकी गायकः गायकी गायकी नास्ति गायिका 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 गायकः गायिका नटः नटी नटी कर्मकरः कर्मकरी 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 सैनिकः सैनिकः सैनिका सैनिकी सैनिका नास्ति सैनिका सैनिकी अनाला सैनिकी अस्तु महोदय प्रथमं सर्वे सावधाने शृण्वन्तु अनन्तरं वदन्तु अस्तु सर्वे म्यूट् मध्ये भवन्तु सर्वे सर्वे एकवारम् अहं वदामि शृण्वन्तु अनन्तरं वदन्तु अस्तु सैनिकः सैनिकी सैनिका अहं वदामि पुनः वदामि अस्तु कृष्णवेणी भगिनी नर्तकः नर्तकी गायकः गायिका सैनिकः सैनिकी आरक्षकः आरक्षिका पाचकः पाचिका नटः नटी चालकः चालिका अस्तु पुनः एकवारम् अहं वदामि नर्तकः नर्तकी गायकः गायिका पाचकः पाचिका पाचकः इत्युक्ते कुक् पाचकः पाचिका चालकः ड्रैवर् चालिका आरक्षकः सोल्जर् सेक्यूरिटी गार्ड आरक्षकः आरक्षकी
सैनिकः सैनिकी वैद्यः वैद्या वैद्यः वैद्या अध्यापकः अध्यापकः अध्यापिका अध्यापकः अध्यापिका छात्रः छात्रः स्टूडेंट छात्रः छात्रा छात्रः छात्रा शिक्षकः शिक्षकः टीचर शिक्षकः शिक्षिका शिक्षकः शिक्षिका पुनः एकवारम् अध्यापकः अध्यापिका छात्रः छात्रा शिक्षकः शिक्षिका सोदरः सोदरी सोदरः सोदरी अस्तु धन्यवादः अस्तु एकनिमिषम् अहं नाम पृच्छामि कोऽपि पुरुषः अस्ति वा सर्वे भगिन्याः सन्ति वा कोऽपि पुरुषः अस्ति वा नास्ति वा गणमध्ये नास्ति अस्तु नीरजा भगिनी अस्ति वा कृपया वीडियो उद्घाटयतु अस्तु वीडियो उद्घाटयतु नीरजा भगिनी वदतु अध्यापकः अध्यापिका शिक्षकः शिक्षिका सैनिकः सैनिका सैनिकी सैनिकी छात्रः छात्रा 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 वैद्यः छात्रः छात्रा छात्रा वैद्यः वैद्य वैद्या सोदरः सोदरी सोदरः सोदरी पाचकः पाचिका पाचका नास्ति पाचिका पाचिका अस्तु सर्वे कृपया म्यूट् मध्ये भवन्तु पुनः महोदय भगिनी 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 की भगिनी सोदरः सहोदरः सहोदरी भगिनी सहोदरी समानं भवति भगिनी भगिनी फॉर मेल भगिनी सहोदरः भगिनी सहोदरः भगिनी इत्युक्ते अहं पुनः वदामि सर्वे शृण्वन्तु मणि भगिनी कृपया म्यूट् मध्ये भवन्तु भगिनी इत्युक्ते सहोदरी भगिनी सहोदरी समानं भवति अवगतं वा कस्तूरी भगिनी अस्तु महोदय अवगतं वा भगिनी सहोदरी सहोदरी सहोदरः अग्रजः अग्रजः अग्रजा अनुजः अनुजा अनुजा अग्रजः अग्रजा अनुजः अनुजा ज्येष्ठः ज्येष्ठा कनिष्ठः कनिष्ठा पुरुषः महिला बालकः बालिका सैनिकः सैनिकी आरक्षकः आरक्षिका गायक गायकी पाचिका गायकः गायिका गायिका अस्तु धन्यवादः अग्रे चषकः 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 कस्तूरी भगिनी म्यूट् मध्ये भवन्तु कृपया
अस्तु धन्यवादः चषकः चषकः अत्र अस्ति चषकः अत्र अस्ति चषकः अत्र अस्ति द्वारं तत्र अस्ति द्वारं द्वारं तत्र अस्ति चषकः अत्र अस्ति द्वारं तत्र अस्ति अस्तु रेल्यानम् अन्यत्र अस्ति रेल्यानम् अन्यत्र अस्ति रेल्यानम् अन्यत्र अस्ति ईश्वरः सर्वत्र अस्ति ईश्वरः सर्वत्र अस्ति एकं गीतं पठितवन्तः ज्ञातवन्तः वा स्मरितवन्तः वा नास्ति अत्र अस्ति नासिका गायन्तु सर्वे गायन्तु अत्र अस्ति नासिका तत्र अस्ति वाटिका एकनिमिषम् अत्र अस्ति नासिका तत्र अस्ति पेटिका अन्यत्र अस्ति वाटिका सर्वत्र अस्ति ईश्वरः सर्वत्र अस्ति ईश्वरः कुत्र अस्ति नासिका वदन्तु कुत्र अस्ति नासिका अत्र अस्ति नासिका कुत्र अस्ति पेटिका तत्र अस्ति पेटिका कुत्र अस्ति वाटिका अन्यत्र अस्ति वाटिका अन्यत्र अस्ति ईश्वरः अस्ति ईश्वरः सर्वत्र अस्ति ईश्वरः अत्र तत्र अन्यत्र सर्वत्र कुत्र कुत्र चषकः मम चषकः मम चषकः डिस्टर्बेन्स् भगिनी सर्वे कृपया म्यूट मध्ये भवन्तु सर्वे एकनिमिषम् ओके मैम एकनिमिषम् अस्तु धन्यवादः चषकः चषकः मम मम चषकः मम चषकः चमसः मम चमसः मम चमसः मम चषकः मम चमसः मम कंसः मम कंसः मम पेटिका मम पेटिका मम छुरिका मम छुरिका मम दूरवाणी मम दूरवाणी मम मम दूरवाणी अस्तु मम नासिका मम नासिका मम कर्णः मम कर्णः मम केशः मम केशः अस्तु मम नासिका अत्र अस्ति मम नासिका अत्र अस्ति अस्तु राजेश्वरी भगिनी अस्तु महोदय राजेश्वरी भगिनी अस्तु महोदय अनम्यूट करोतु अस्तु भवत्याः नासिका कुत्र अस्ति मम नासिका मम नासिका अत्र अस्ति नासिका अत्र अस्ति भवत्याः
भवत्याः नासिका कुत्र अस्ति? मम नासिका अत्र अस्ति। उत्तमम् उत्तमम्। कस्तूरी भगिनी, भवत्याः उपनेत्रं कुत्र अस्ति? मम मम भवत्याः मम उपनेत्रं मम उपनेत्रम् अत्र अस्ति। अत्र अस्ति। मम उपनेत्रम् अत्र अस्ति। अस्तु श्वेता भगिनी, भवत्याः दूरवाणी कुत्र अस्ति? मम दूरवाणी अत्र अस्ति। अत्र अस्ति। उत्तमं, धन्यवादः। महोदय अत्र वा अत्र? अत्र अत्र दा नास्ति, अत्र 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 यत्र अत्र यत्र रघुनाथ कीर्तनं तत्र तत्र अत्र तत्र तकारं दकारं नास्ति, यद्रा नास्ति, तद्रा नास्ति, तत्र। अस्तु, क्षम्यताम्। रवि भगिनी वा महोदया वा अन्य कोऽपि महोदया अस्ति चेत् हस्तम् उन्नयतु कृपया। पुरुषः अस्ति चेत् किं वदतु इति वक्तव्यम्। अन्य कोऽपि पुरुषः अस्ति? सर्वे भगिन्याः सन्ति? भगिनी सर्वे? एकः पुरुषः नास्ति? एकः पुरुषः अपि नास्ति? नास्ति। अस्ति अस्ति अस्ति। दण्डे मधुसूदन राव महोदय कृपया उद्घाटयतु। मम नासिका, मम चषकः, मम चमसः, मम दूरवाणी, मम कर्णः, मम केशः, मम सङ्गणकम्। सङ्गणकम् इत्युक्ते कंप्यूटर्। मम सङ्गणकम्। अस्तु, मम कङ्कणम्, मम मम। भवत्याः उपनेत्रं कुत्र अस्ति? कस्तूरी भगिनी पुनः एकवारं वदतु। मम मम उपनेत्रम् अत्र अस्ति। मम उपनेत्रम् अत्र अस्ति। भवत्याः भवत्याः। मधुसूदन महोदय, भवतः सङ्गणकं कुत्र अस्ति? भवतः मम मम उत्तरं ददातु। मम मम कङ्कणं सङ्गणकं सङ्गणकं कंप्यूटर्। मम सङ्गणकम् अत्र अस्ति। अत्र अस्ति वा? अत्र अस्ति वा? अत्र अस्ति। समीपे अस्ति वा? एकनिमिषं सुधा भगिनी, समीपे अस्ति वा मधुसूदन महोदय? नास्ति, अत्र अस्ति। कुत्र अस्ति? अत्र मम सङ्गणकम् अत्र अस्ति। अत्र इत्युक्ते समीपे अस्ति वा सङ्गणकं? दूरे अस्ति, तत्र अस्ति। तत्र दूरे अस्ति चेत् तत्र। तत्र पूर्वकक्षां न अभवत्, इदानीमेव। अस्तु अस्तु, चिन्ता मास्तु। अत्र इत्युक्ते समीपे अस्ति। मम नासिका समीपे अस्ति। मम नासिका मम नासिका अत्र अस्ति। अत्र अस्ति। अहं प्रश्नं पृच्छामि, भवतः नासिका कुत्र अस्ति? मम नासिका अत्र अस्ति। उत्तमं, मम नासिका अत्र अस्ति। भवतः युतकं कुत्र अस्ति? युतकम् इत्युक्ते शर्ट्। मम युतकं मम कुचकं युतकं अत्र अस्ति। अत्र अस्ति। उत्तमं। हस्तघटी कुत्र अस्ति? भवतः हस्तघटी कुत्र अस्ति? हस्तघटी रिस्ट् वाच्। हस्तघटी मम हस्तघटी अत्र अस्ति। अत्र अस्ति। उत्तमम् उत्तमं। भवतः कार्यालये, एकनिमिषं, भवतः कार्यालये कुत्र अस्ति? कार्यालये कुत्र अस्ति? कार्यालये अन्यत्र अस्ति। अन्यत्र अस्ति। भगिनी एकनिमिषं, कार्यालयम् अन्यत्र अस्ति। अन्ये सर्वे कृपया म्यूट् मध्ये भवन्तु। अहं मधुसूदन महोदयस्य कृते प्रश्नं पृच्छामि। अस्तु, मधुसूदन महोदय,
अस्तु कार्यालये भवतः कार्यालये कुत्र अस्ति? मम कार्यालयम् अन्यत्र अस्ति कार्यालयं नास्ति, कार्यालये अन्यत्र अस्ति। कार्यालय अन्यत्र मम कार्यालयः अन्यत्र मम कार्यालयम् अन्यत्र अस्ति। अवगतं वा मधुसूदन महोदय? अवगतं वा? अस्तु महोदय। अस्तु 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 महोदय, अस्तु सम्यक्। पुनः एकवारम् अहं वदामि। मम, सर्वे अभिनयं कृत्वा वदन्तु। मम उच्चैः, म्यूट् मध्ये मास्तु, सर्वे म्यूट् मध्ये उच्चैः मुखम् उद्घाटय वदन्तु। मुखं मतलब मुखम् इत्युक्ते वदनं नास्ति, अस्तु? मुखं मम भवतः, मधुसूदन महोदय कृते भवतः, राजेशः भवतः, महेशः भवतः, सुरेशः भवतः, अस्तु? कस्तूरी भगिनी भवत्याः, भारती भगिनी भवत्याः, सुधा भगिनी भवत्याः, भगिनी भवत्याः। अस्तु, अहम् एकं पदं वदामि। त्रीणि वाक्यानि वदन्तु। मम, भवतः, भवत्याः। यथा अहम् एकम् उदाहरणं वदामि, प्रथमं शृण्वन्तु सर्वे। मम उपनेत्रम्, उपनेत्रं पदं। मम उपनेत्रं, भवतः उपनेत्रं, भवत्याः उपनेत्रम्। अस्तु, अवगतं वा? मम सङ्गणकं, भवतः सङ्गणकं, भवत्याः सङ्गणकम्। अस्तु, सर्वे म्यूट् मध्ये भवन्तु पुनः। अनुराधा भगिनी दूरवाणी, त्रीणि वाक्यानि। दूरवाणी, मम दूरवाणी, भवतः दूरवाणी, भवत्याः दूरवाणी। उत्तमं। कस्तूरी भगिनी चषकः, मम चषकः, भवतः चषकः, भवत्याः चषकः। उत्तमम् उत्तमम्। औषधं, मणि भगिनी मम औषधं, भवतः औषधं, भवत्याः औषधं, भवत्याः औषधम्। अस्तु, पेटिका, भारती भगिनी मम पेटिका, भवतः पेटिका, भवत्याः पेटिका। उत्तमं। मधुसूदन महोदय कंसः, मम कंसः, भवतः कंसः, भवत्याः कंसः। कंसः, मम कंसः, भवतः कंसः, भवत्याः कंसः। मम जननी, मम जनकः, मम पुत्रः, मम सहोदरः, मम सहोदरी। भवतः जनकः, भवतः सहोदरः, भवतः पुत्रः, भवतः पितामहः, भवतः जननी। भवत्याः जनकः, भवत्याः पुत्रः, भवत्याः सहोदरः, भवत्याः सहोदरी। भवत्याः पितामहः, भवत्याः पुत्रः, भवत्याः पुत्री। अवगतम्? मम सहोदरः, मम सहोदरः अत्र अस्ति। मम सहोदरः अत्र अस्ति। कस्तूरी भगिनी भवत्याः सहोदरः कुत्र अस्ति? मम सहोदरः अन्यत्र अस्ति। अस्तु, धन्यवादः। उत्तमम् उत्तमं, धन्यवादः। अनुराधा भगिनी आम् मम महोदय। जनकः अन्यत्र अस्ति। मम जनकः अन्यत्र अस्ति। भवत्याः जनकः कुत्र अस्ति? मम जनकः अन्यत्र अस्ति। जनकः नास्ति, जनकः विसर्ग। मम जनकः अन्यत्र अस्ति।
उत्तमं धन्यवादः CSR मूर्ति महोदये मम पुत्रः अत्र अस्ति भवतः पुत्रः कुत्र अस्ति मम पुत्रः अन्यत्र अस्ति अन्यत्र अस्ति मम पुत्रः अन्यत्र अस्ति उत्तमं सुधा भगिनी मम पुत्री अत्र अस्ति मम पुत्री अत्र अस्ति भवत्या सुधा भगिनी भवत्याः पुत्री कुत्र अस्ति मम पुत्री अन्यत्र अस्ति मम पुत्री अन्यत्र अस्ति अन्यत्र अस्ति धन्यवादः धन्यवादः मधुसूदन महोदय मम जननी अन्यत्र अस्ति मम जननी अन्यत्र अस्ति भवतः जननी कुत्र अस्ति मम जननी अन्यत्र अस्ति धन्यवादः मम जननी अन्यत्र अस्ति मम भवतः महोदय कृपया म्यूट् मध्ये भवन्तु సిటీ అంత అడ్వాన్స్ అయితేనే మన పల్లె వాతావరణం పల్లె రుచి వేరు ఈ మనమరాలు रजनी महोदय धन्यवादः मम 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 नाम वासवदत्ता मम नाम मम नासिका मम सोदरः मम जनकः मम नाम वासवदत्ता मधुसूदन महोदय भवतः नाम किम् मधुसूदन महोदय अस्ति वा मम नाम मधुसूदन रावः मधुसूदनः इत्युक्ते मधुसूदनः मधुसूदन रावः अस्तु धन्यवादः मम नाम वासवदत्ता कस्तूरी भगिनी भवत्याः नाम किम् अनम्यूट करोतु मम नाम कस्तूरी अस्तु धन्यवादः धन्यवादः मम नाम नरेशः उदाहरणं मम नाम नरेशः भारती भगिनी भवत्याः नाम किम् मम नाम भारती भारती भा महाप्राणमस्ति भारती भारती अस्तु धन्यवादः मम नाम भवतः नाम भवत्याः नाम सर्वे वदन्तु मम नाम मम नाम भवतः नाम भवत्याः नाम मम नाम वासवदत्ता भवतः नाम रमेशः भवत्याः नाम भारती त्रीणि वाक्यानि वदन्तु सर्वे मम नाम भवतः नाम भवत्याः नाम अनुराधा भगिनी हाँ महोदय मम नाम अनुराधा भवतः नाम नरेशः भवत्याः नाम सुधा सुधा उत्तमम् उत्तमं रवि मा भगिनी अस्ति वा अस्ति अस्तु मम मम नाम मानसा भवतः नाम रामः भवत्याः नाम नलिनी नलिनी उत्तमं भारती भगिनी मम नाम कृपया अभ्यासे मम नाम भारती भवतः नाम रमेशः भवत्याः नाम सुधा सुधा अस्तु धन्यवादः श्वेता रेड्डी भगिनी अस्ति वा अस्ति महोदय
मम नाम श्वेता भवतः नाम CSR महोदये भवत्याः नाम महोदयः भवत्याः नाम सुधा सुधा उत्तमं वरलक्ष्मी भगिनी अस्ति वा अस्तु महोदय आ, मम नाम वरलक्ष्मी भवतः नाम नरेन्द्रः भवत्याः नाम हैमा हैमा उत्तमं सर्वे सम्यक् रूपेण अवगच्छन्ति वा मम जनकः नाम मम जनकः नाम मम जनन्याः नाम अस्तु मम भवतः भवत्याः प्रश्नं पृच्छति चेत् मम नाम किम् मम नाम किम् तव नाम वासवी भवत्याः नाम वासवदत्ता महोदये पृच्छतु मम नाम किम् उत्तरं ददातु प्रश्नं पृच्छामि भवत्याः नाम वासुदेवदत्ता नास्ति वासवदत्ता अस्तु अस्तु मम नाम किम् पुनः नाम वासवदत्ता अर्चना भगिनी प्रश्नं पृच्छतु मम नाम किम् मम नाम किम् कस्तूरी भगिनी उत्तरं ददातु मम नाम कस्तूरी तव नाम किम् भवत्याः नाम अर्चना एकनिमिषं सर्वे कोलाहलं मास्तु मम नाम कस्तूरी अर्चना भगिनी कस्तूरी भगिनी सम्भाषणं करोतु प्रश्नं पृच्छतु अर्चना भगिनी मम नाम किम् कस्तूरी भगिनी मम नाम किम् भवत्याः नाम नलिनी नलिनी अर्चना भवत्याः नाम अर्चना मम नाम कस्तूरी मम नाम किं प्रश्नं पृच्छतु पुनः मम नाम किम् अर्चना महोदये भगिनी भवत्याः नाम कस्तूरी अस्तु धन्यवादः CSR महोदय अस्ति वा अस्ति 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 CSR महोदयतः प्रश्नं पृच्छतु अर्चना भगिनी CSR महोदय मम नाम किम् मम नाम किम् अर्चना भगिनी भवतः नाम CSR मूर्तिः उत्तमं CSR मूर्ति महोदय प्रश्नं पृच्छतु अर्चना भगिन्यां भवत्याः नाम किम् मम नाम अर्चना उत्तमम् उत्तमं कृष्णवेणी भगिनी रवि उमा मानसा भगिनी सम्भाषणम् आरम्भं करोतु मम नाम मानसा मम नाम मानसा नास्ति मम नाम किं प्रश्नं पृच्छतु अस्ति मम नाम किम् कृष्णवेणी भगिनी नाम भवत्याः नाम मानसा प्रश्नं पृच्छतु भवत्याः नाम किम् मम नाम कृष्णवेणी उत्तमम् उत्तमं कृष्णवेणी भगिनी रवि भगिनीं प्रश्नं पृच्छतु भवत्याः नाम किम् मम नाम मानसा उत्तमम् उत्तमं सम्यक् सम्यक् सर्वे अवगतं वा मम भवतः भवत्याः मम भवतः भवत्याः अस्तु संख्या एकं गीतं शृण्मः अहं स्क्रीन् शेर् करोमि सर्वे कृपया म्यूट् मध्ये भवन्तु अन्यथा कोलाहलम्
दर्शयति वा सर्वे? आं महोदये। प्रथमं सर्वे म्यूट् मध्ये वदन्तु। अहम् एकवारं वदामि, सर्वे अनुवदन्तु, अनुगायन्तु गीतम्। हलो हलो मास्तु गायतु। हलो हलो मास्तु हरि ओम वदतु। हरि गुड मॉर्निंग मास्तु। गुड मॉर्निंग प्रभातं वदतु। सुप्रभातं वदतु। सॉरी सॉरी मास्तु क्षम्यतां वदतु। थैंक यू मास्तु। थैंक यू वदतु। सर्वे म्यूट मध्ये गायन्तु। भिन्नः भिन्नः आगच्छति, कोलाहलं भवति। पुनः हलो हलो मास्तु। हरि ओम वदतु। गुड मॉर्निंग मास्तु। सुप्रभातं वदतु। सॉरी सॉरी मास्तु। वदतु। थैंक यू मास्तु। धन्यवादः मास्तु। नाना थैंक यू वदतु वदतु वदतु। धन्यवादः वदतु। वेलकम वेलकम मास्तु। वेलकम मास्तु। स्वागतं वदतु। स्वागतं वदतु। स्वागतं वदतु। डोंट वरी मास्तु। डोंट वरी ओके ओके समानं भवति। चिंता मास्तु वदतु। चिंता मास्तु वदतु। चिंता मास्तु वदतु। चिंता मास्तु वदतु। नाइट मास्तु। गुड नाइट मास्तु। शुभरात्रि वदतु। टाटा बाय बाय मास्तु। टाटा बाय बाय मास्तु। राम राम वदतु। see you मास्तु। पुनर्मिलामः वदतु। वदतु। आङ्ग्लेयं मास्तु। संस्कृतं वदतु। आङ्ग्लेयं मास्तु। संस्कृतं वदतु। संस्कृतं वदतु। अस्तु। एका भगिनी वा एका महोदय अस्ति चेत् एकवारं गीतं गायतु। अहं वदामि वदामि नास्ति, गायामि। गायतु। अहं गायामि। हलो हलो मास्तु। हरि ओम वदतु। गुड मॉर्निंग मास्तु। सुप्रभातम्। गुड मॉर्निंग वदतु। सुप्रभातं वदतु। क्षम्यतां वदतु। Thank you मास्तु। वेलकम मास्तु।
स्वागतं स्वागतं वदतु वदतु डोंट वरी Don't मास्तु चिन्तामास्तु वदतु मास्तु शुभरात्रिः वदतु शुभरात्रि वदतु बाय बाय मास्तु राम राम वदतु पुनर्मिलामः वदतु आङ्ग्लं मास्तु संस्कृतं वदतु संस्कृतं वदतु సంస్కృతేన సంభాషణం ఆరంభం కుర్మః సర్వే అద్య ప్రారభ్య సర్వే సంభాషణం సమ్యక్ సమ్యక్ లఘు లఘు వాక్యాని అస్తు महोदय गीतं सम्यक् अस्ति గీతం సమ్యక్ అస్తి बहु సర్వే सुन्दरम् अस्ति सुन्दरम् అహం గణమధ్యే ప్రేషయామి वाक्यानि बहु सर्वे- उत्तमम् बहु उत्तमं सर्वे क्षम्यता सारी सारी नो नो वाट नास्ति क्षम्यतां धन्यवादः चिन्ता मास्तु चिन्ता वाट् इत्युक्ते किं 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 हरि ओम वदतु हरि ओम गुड मॉर्निंग हेलो नास्ति गुड मॉर्निंग हेलो अस्माकं राम राम विदेशीय संस्कारं हलो हलो हरि ओम अस्तु अस्तु संख्याः एकविषयं 3 निमिषाः वदन्ति संख्याः विषये एकवारम् एकम् एकम् एकं द्वे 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 एकम् द्वे द्वे एकं त्रीणि एकं द्वे त्रीणि चत्वारि वारि एकं एकं द्वे त्रीणि चत्वारि पञ्च पञ्च मध्ये वदन्तु सर्वे कृपया म्यूट् करोतु अहं वदामि प्रथमं सर्वे शृण्वन्तु सम्यक् रूपेण शृण्वन्तु एकम् अभिनयं कृत्वा म्यूट् मध्ये उच्चैः वदन्तु गृहमध्ये एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश पुनः एकवारम् अहं वदामि एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश अस्तु सुधा भगिनी अभिनयं कृत्वा वीडियो उद्घाटयतु नो चेत् एक नास्ति द्वि त्रीणि द्वे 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 सुधा भगिनी एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश उत्तमम् उत्तमं भगिनी उत्तमं दश दश कस्तूरी भगिनी अहं वदामि महोदय अनुराधा भगिनी वीडियो उद्घाटयतु अनुराधा भगिनी मैडम वीडियो उद्घाटयति चेत् क्षम्यतां महोदय एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश धन्यवादः अस्तु अहं वदामि भगिनी कस्तूरी भगिनी
अहं वदामि कस्तूरी भगिनी मणि भगिनी एकनिमिषम् अनन्तरम् अस्तु एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश सम्यक् मणि भगिनी एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश सम्यक् महोदय CSR मूर्ति महोदय वक्तुं शक्यते वा एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश अस्तु सम्यक् रूपेण सर्वे अवगतं वा अस्तु शान्तिमन्त्रम् उक्त्वा वर्गं समापयामः सन्देहाः प्रश्नाः सन्ति चेत् अनन्तरं पृच्छतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु सर्वे गृहमध्ये सम्यक् रूपेण निश्चयेन लघु लघु वाक्यं सम्भाषणं कर्तुम् आरम्भं कुर्मः लघु लघु वाक्यं हरि ओम दूरवाणी आगच्छति हलो हलो नास्ति हरि ओम आरम्भं करोतु प्रथमं सर्वे हसन्ति चिन्ता मास्तु सर्वे हसन्ति हरि ओम कथमस्ति किमस्ति सर्वे हसन्ति चिन्ता मास्तु हरि ओम गृहमध्ये पुत्रः अस्ति पुत्री अस्ति गुड नाइट मास्तु शुभरात्रिः वदतु गृह आगच्छति पुत्रः विद्यालयतः गृह आगच्छति जलम् आवश्यकं वा पृच्छतु जलं सर्वे जानाति खलु जलं सर्वे जानाति खलु आं वा न जानाति आवश्यकं सर्वे जानाति आवश्यकमपि सर्वे जानाति सर्वे जानन्ति अस्तु अहं भगिन्या सह दूरवाणीं राम राम చెప్తాను అని రామ్ రామ్ ఉక్తవతి ఆల్రెడీ ధన్యవాదः वदामि कक्षा मध्ये सर्वे संस्कृतेन सम्भाषणं करोतु तेलुगु मास्तु आङ्ग्लेयं मास्तु संस्कृत कक्षा संस्कृतेन सम्भाषणं करोति चेत् सम्भाषणम् आगच्छति अनर्गलेन सम्भाषणं करोमि चेत् कथं भवति तेलुगु माध्यमेन संभाषण पाठयामि तेलुगु माध्यमेन गीतां पाठयामि तेलुगु माध्यमेन भगवद्गीता पाठयामि संस्कृतेन सम्भाषणं संस्कृतेन गीतां पाठयामि संस्कृतेन रामायणं पाठयामि संस्कृतेन सर्वे श्लोकान् संस्कृते अस्ति ललिता सहस्रनामं तेलुगु अस्ति वा संस्कृतम् अस्ति वा तेलुगु नास्ति सर्वे अनुवदन्ति तेलुगु माध्यमे तेलुगु भाषायाम् अनुवादं करोतु पठनं शुरू करोतु पठनम् आरम्भं करोति महोदय सम्यक् बहु आसक्ति संस्कृत भाषा सरलम् अस्ति संस्कृत भाषा सरलम् अस्ति व्यावहारिक आसक्ति हाँ गृहमध्ये बहुपदानि अहं जानामि अस्तु अस्तु सर्वे जानाति सर्वे निश्चयेन अभ्यासं सर्वे जानाति खलु सर्वे जानन्ति संस्कृत भाषा वदामि संस्कृत भाषायां वदामि धन्यवादः अस्तु उत्तमम् अहं संस्कृत श्लोकं वदामि संस्कृत गीतं गायामि संस्कृतं सम्भाषणं न करोमि करोमि महोदय प्रयत्नं करोमि प्रयत्नं करोतु
अद्य कुर्वामि आरभ्य कुर्वामि प्रयत्नं करोतु प्रथमं गीतं शृणु हलो हलो मास्तु सुप्रभातं गुड मॉर्निंग मास्तु हरि ओम राम राम नमस्कारः प्रणामः धन्यवादः अस्तु पुनर्मिलामः पुनर्मिलामः क्षम्यतां शुभ सायंत्रम शुभ सायंत्रम శుభోదయం शुभोदयं अन्यजनाः हसति हसति रात्रि अन्यजनाः हसति अन्यजनाः हसति हसन्ति संस्कृतं वदामि चेत् अन्यजनाः हसति जनाः हसन्ति चिन्ता मास्तु हसन्ति प्रथमं सर्वे हसन्ति अस्तु चिन्ता मास्तु अस्तु धन्यवादः पुनर्मिलामः भौमवासरे अग्रिम भौमवासरे चतुर्वादने पुनर्मेलिष्यामः महोदय महोदय सन्देहः सन्ति वा वदतु एकः सन्देहः धन्यवादः पुल्लिङ्ग वा भवतः वदतु स्त्रीलिङ्गः अस्ति चेत् भवत्याः किं वदतु भवत्या किं न वदतु भवत्या किं वदतु संस्कृत व्याकरणं आगच्छति चेत् अवगच्छतु अस्तु महोदय भवत्याः भवतः अस्तु भवत्याः अर्थं भवतः भवत्याः अर्थं भवतः is male भवतः is female जेंडर पुल्लिंगम भवतः भवत्याः स्त्रीलिंगम ఆవిడ సందేహం గౌరవంగా చెప్పడం మీరు అనేసి ఆవిడ సందేహం రెండింటికి విసర్గ ఎందుకు వచ్చింది అని నేను అనుకుంటున్నాను అవునవును అదే మనకి పుల్లింగ శబ్దాలకి మాత్రమే విసర్గ వచ్చింది అన్నారు కదా మరి ఇక్కడ ఏమిటి భవత్యా అని రాకుండా భవత్యాహ అని వచ్చింది అలా వస్తాయి అన్ని విసర్గలు ఉన్నవన్నీ పుల్లింగాలు కావు అవి మనం ఇంత తక్కువ సమయంలో ఇంత చిన్న 3వ క్లాసుల దగ్గర మనం చెప్పుకోలేము అది మనకి ప్రౌఢ సంస్కృతం కొద్దిగా పైకి వెళ్ళిన తర్వాత అర్థమవుతుంది మీకు వస్తూ ఇప్పుడు మీరు మళ్ళీ ఆంగ్లంలో మాట్లాడుతున్నారు కనీసం మాతృభాషను కూడా వదిలేశారు ఆంగ్లంలోకి వెళ్ళిపోతారు ఈజ్ మాస్కులైన్ ఎందుకు అర్థం కాదు ఇక్కడ వారికి ఎవరికి నపుంసకలింగం అంటే అర్థమవుతుంది కదా అందరికి మేడం మహోదయ ప్లీజ్ మీ పేరేంటి అనడానికి భవతః అంటాం కదా అంతే కదా దాని అర్థం భవత్యాః పుల్లింగः अस्ति चेत् भवतः स्त्रीलिंगः अस्ति चेत् भवत्याः नाम किम् మీ పేరేంటి అనడానికి అంతే కదా గౌరవం మీ పేరు అనడానికి తవ నామ అనకుండా భవత్యాః భవతః మీ పేరు అదే గౌరవంగా అడగడానికి భవతః అంటాం మహోదయ ప్లీజ్ ఇన్స్టాన్స్ कृपया सर्वे आगच्छन्तु समयः जातः विलम्बः जातः सर्वे आगच्छन्तु कृपया गणमध्ये रजनी महोदय कृपया आगच्छन्तु प्रेषयति अस्तु अस्तु धन्यवादः पुनर्मिलामः धन्यवादः మహోదయ